अथ श्रीस्कन्दमाता स्तोत्रम्। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावते नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावते नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां। सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावते नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावते नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्व्यरोचिरोविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावते नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। श्रीस्कन्दमाता स्तोत्रं श्रीस्कन्दमाता देव्यार्पणमस्तु।